ओम मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य सप्तमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ सावनडुहः इत्यत्र मूले अमाचनुं न बाध्यते इत्यत्र आमाचनुं न बाध्यते इति यः पाठभेदः दृश्यते तं पाठभेदमादाय वयं कांश्चन सिद्धान्तान् तत्र पठितवन्तः। नाम कथञ्चित् तत्र नुमः प्रवृत्तिः भवत्येव। आं वा भवतु सम्बोधने अं वा भवतु इत्याभ्याम् अयं नुं न बाध्यते इति अस्माभिः तत्र पठितं। ततः प्रथमाविभक्तेः एकवचने सोः लोपे सति अनड्वान् इति रूपं तत्र साधितं। तत्रैव च उक्तं यत् सोः लोपे सति नुंविधिसामर्थ्यात् वसुस्रंसु ध्वंस्वर्णहान्दः इति वक्ष्यमाणदविधिः अथवा वक्ष्यमाणः दत्वविधिः न प्राप्तः भवति हकारस्य। नाम अनड्वान् इत्यत्र द्वितीयः यः नकारः वर्तते तस्य नकारस्य दत्वं न भवति इति अस्माभिः तत्र पठितं। ततः परं संयोगान्तलोपस्य असिद्धत्वान् न लोपो न इति। नाम अनड्वान् इति यदा सिद्धं भवति तदा तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्मै सूत्राय अन्ते नकारः एव न लभ्यते। अन्ते नकारः एव न लभ्यते इति कृत्वा तस्य स्थाने दत्वं क्षन्तव्यः। दत्वम् इति नाम न लोपः तस्य नकारस्य न भवति असिद्धत्वात्। यतोहि न लोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ संयोगान्तलोपः असिद्धः भवति। अतः कृत्वा अनड्वान् इति रूपं साधितं। ततः सम्बोधने अं सम्बुद्धौ इति सूत्रं पठितम्। इति सूत्रेण अमागमः विशेषः तत्र पठितः। चतुर्णोः अं स्यात् सम्बुद्धौ इति तस्य अर्थः दृष्टः। आमः अयम् अपवादः भवति इत्यपि च तत्र उक्तम्। हे अनड्वन् इति रूपं साधितम्। अनड्वाहौ अनड्वाहः अनडुहः अनडुहा इत्यादीनि रूपाणि तत्र दृष्टानि साधितानि च। ततः भ्यामादौ परतः नाम यत्र पदान्तत्वं लभ्यते अनडुः इति शब्दस्य स्वादिष्वसर्वनामस्थाने इत्यनेन तच्च भ्यामादौ परतः एव सम्भवति। भ्यामादौ अपि हलादिविभक्तिः या परतः भवति तदैव सम्भवति। तत्र दत्वविधायकं सूत्रम् अस्माभिः पठितं। वसुस्रंसु ध्वंस्वनडुहान्दः इति। तेन सूत्रेण अनडुः इति शब्दस्य हकारस्य पदान्ते विद्यमानस्य दत्वं विधीयते। अस्य सूत्रस्य अर्थः अपि दृष्टः। सान्तवस्वन्तस्य स्रंस्वादेः च दः स्यात् पदान्ते अनडुभ्याम् इत्यादीनि तत्र रूपाणि साधितानि अस्माभिः। तत्र दलप्रयोजनं दृष्टं। सान्तः इति किं विद्वान् इति। नाम विद्वान् शब्दः यद्यपि वसुप्रत्ययान्तः वर्तते तथापि अत्र इदानीं सकारान्तत्वं न दृश्यते। अतः प्रकृते यः नकारः वर्तते तस्य नकारस्य दत्वं न भवति इति। ततः तत्र अग्रे उक्तं पदान्तः इति किं स्रस्तम् इति। तत्र स्रस्तं ध्वस्तम् इत्यत्र नाम स्रंसु ध्वंसु इति धातोः क्तप्रत्यये परतः यद्यपि धातुः भवति परन्तु क्विबादिकं कृत्वा तत्र तस्य नैव धातुरेव भवति। यतः धातोः एव क्तप्रत्ययः विधीयते। तस्य सकारस्य स्थाने दत्वं न भवति। कुतः अनयोः सकारः पदस्य अन्ते न लभ्यते इति कृत्वा स्वादिष्व सर्वनामस्थाने इत्यस्य अप्रवृत्तेः अतः तत्र दत्वं न भवति। समीचीनं। तत्रैव विद्वांसौ अनड्वाहौ
इत्याद्यपि प्रत्युदाहार्यम् इति व्याख्यात्रा उक्तं। तच्च कथं प्रत्युदाहरणं सम्भवति इत्यस्मिन् विषये अस्माभिरपि काचित् चर्चा तत्र विहिता। सम्यक्। ततः तुरासाह इति शब्दः हकारान्तः कश्चन भवति यः, तस्य विषये अस्माभिः पठनम् आरब्धम्। तत्र तुरासाह इत्यत्र यः अन्ते विद्यमानः हकारः, तस्य हकारस्य ढत्वं विधीयते आदौ। तुरा साढ इति शब्दः सिद्धः भवति। तस्याम् अवस्थायां तत्र षत्वविधायकं सूत्रं यद्भवति तस्य सूत्रस्य अस्माभिः आरम्भः कृतः, यतः अस्माकं कृते तत्र तुराषाट् तुराषाड् तुरासाहु तुरासाहः इत्यादीनि रूपाणि अपेक्षितानि वर्तन्ते। अतः तत्र षत्वविधायकं सूत्रम् अस्माभिः आरब्धं वर्तते। तत्र इन्द्रस्य नामान्तरं भवति तुराषाट् इति। तुरम् अर्थात् वेगवन्तं साहयति, साहयति अर्थात् अभिभवति, अर्थात् पराजयते, तस्य पराजयं कारयति यः, सः भवति तुराषाट्। सम्यक्। तत्र कोशे इतोपि विशिष्टान् अर्थान् अत्र द्रष्टुं शक्नुमः। प्रसिद्धः अर्थः मया भवत्सु अत्र उपस्थापितः। अस्तु, तर्हि ढत्वानन्तरं षत्वविधायकं सूत्रं सुप्रत्ययपरतः अस्माभिः तत्र आरब्धं वर्तते। समीचीनं। ततः तत्र नाम अस्य सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः वर्तते। एतावता अस्य सूत्रस्य पदच्छेदः एव केवलः अस्माभिः कृतः वर्तते। समीचीनं। गतपाठस्य अन्ते अस्माभिः व्याख्यायाः पङ्क्तिः इत्थं पठिता। अथ तुरासाः शब्दात् सोर्हल्ङ्यादिलोपे हस्य ढत्वे कृते विशेषमाह नाम विशेषं कथयति। कं विशेषमाह इत्येतत् सहेस्साडस्सः, तावदेव। सहेसाडस्सः इत्यत्र सहेः इति षष्ठ्यन्तं भवति, साडः इति षष्ठ्यन्तं भवति, सः इति प्रथमान्तं भवति इति एतावदेव अस्माभिः पठितं वर्तते। इतः अग्रे अधुना अस्माभिः तत्र पठनीयं वर्तते। समीचीनं। तत्र अधुना हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः आरब्धः भवति। तत्र उच्यते व्याख्यात्रा अग्रे पश्यन्तु। इक्ष्तिपौ धातुनिर्देशे इति शहमर्षणे इति धातोः इक् प्रत्यये धात्वादेशस्सः इति शस्य सत्वे सहि शब्दः। नाम सूत्रे सहेः इति षष्ठ्यन्तम् अस्ति इति यदुक्तं तद्विषये कथयन्नस्ति। मानव नाम इकानिर्देशः कृतः वर्तते। क्वचित् ष्टिपानिर्देशः करोति, क्वचित् इकानिर्देशः करोति, तत्र प्रयोजनं भवति। समीचीनं। कथयति इक्ष्तिपौ धातुनिर्देशे इति शहमर्षणे नाम वस्तुतः तत्र कः धातुः, शहमर्षणे इति धातुः वर्तते। तस्य शहमर्षणे धातोः इक् प्रत्यये नाम निर्देशार्थं केवलः इक् प्रत्ययः स्वीकृतः वर्तते। धात्वादेशस्सः इत्यनेन शः इत्यस्य शकारस्य सत्वं विधीयते इति शस्य सत्वे सहि शब्दः नाम शकारस्य सत्वं भवति, सहि शब्दः च सिद्धः भवति। कोऽर्थः अर्थात् शहमर्षणे इति धातुः यः वर्तते तस्मात् लब्धः सः इति अर्थः लभ्यते। कथयति साडः इति कृतढत्वडत्ववृद्धेरनुकरणम्। एवं खलु। नाम सः नाम तत्र तुर उपपदे सति सः इति भवति।
ततश्च णि प्रत्ययः परतः भवति। णि कः प्रत्ययः? णि अथवा क्विप्, तद् वक्ष्यते, अग्रे वक्ष्यते। ततः तत्र तुर सः णि अथवा क्विप् तस्य सर्वलोपः भवति। कथयति व्याख्यातः? कृतढत्वं नाम ढत्वं कृतं केन? होढः इत्यनेन। डत्वम् एवं खलु, नाम पदान्त जष्ट्वात् डत्वं लभ्यते, ढकारस्य डकारः भवति। का स्थितिः लभ्यते? तुर सड् इति स्थितिः लब्धः खलु। तुर सड् कथयति? वृद्धेः अनुकरणं, नाम वृद्धिः अपि तत्र विधीयते, विधास्यते अस्माभिः। केन? अत उपधायाः। सः इत्यत्र सड् इत्यत्र सकारोत्तरवर्ती यः अकारः वर्तते तस्य स्थाने आ इति वृद्धिवर्णः अस्माभिः करिष्यते। अतः तुरा साड् इति तत्र अस्माकं सविधे यल्लभ्यते तत्र यः साड् इति वर्तते तस्य अनुकरणं सूत्रे कृतं वर्तते। किं? साडः इति। एवं खलु, नाम सः सहेः यः साड् इति जातः वर्तते, सः धातोः सकाशात् यः साड् इति लब्धः वर्तते तस्य साडः। सः धातोः च साड् कथं लभ्यते इति उक्तमेव। सम्यक्। सः धातुः नाम तुर् उपपदे सः धातोः णि वा क्वि वा क्विप् वा णिः वा क्विप् वा, सम्यक्। ततश्च हकारस्य ढत्वं, तस्य डत्वम्, उपधः वृद्धिः, तदनन्तरं साड् इति लभ्यते। तुरा साड् इति शब्दे तस्य साड् इत्यस्य अनुकरणं विधाय, प्रकृतेः अनुकरणं विधाय सूत्रे निर्देशः कृतः वर्तते साडः। अर्थात् सः धातोः निष्पद्यते यः साड् इति शब्दः तस्य इति अर्थः। समीचीनं। तदाह साड्रूपस्य इति मूले पश्यन्तु सूत्रार्थं। साड्रूपस्य सहेः सस्य, नाम साड्रूपः वर्तते यः सहि धातुः इदानीम् अग्रिमप्रक्रिया कारणात् साड् रूपेण श्रूयमाणः यः वर्तते तस्य सस्य, नाम सहेः यः सहेः सकाशात् लब्धः यः साड्, तत्र यः वर्तते सकारः, तस्य सकारस्य मूर्धन्यादेशः स्यात्। व्याख्याता कथयति मूर्धन्येति, कथयति अपदान्तस्य मूर्धन्यः इति तदधिकारादिति भावः। एवं खलु, नाम तस्मिन् अधिकारे इदं वर्तते, अतः इति तदधिकारादिति भावः। तत्र मूर्धन्यः इत्यस्य अर्थं कथयति। किं? मूर्धनी भवो मूर्धन्यः, मूर्धस्थानकः इत्यर्थः। ऋटुरषाणां दन्ताः एते भवन्ति मूर्धन्याः, मूर्धनि एते भवन्ति, अर्थात् मूर्ध्नि एतेषाम् उच्चारणस्थानं वर्तते, अथवा मूर्धा एतेषाम् उच्चारणस्थानं वर्तते। मूर्ध्नि एतेषाम् उच्चारणं भवति इति नैव, मूर्धनि एतेषाम् उच्चारणं भवति इति। मूर्ध्नि इत्यपि रूपं स्यात् विभाषाग्निश्योः इति अहं चिन्तयामि। अस्तु, मूर्धनि इति तु अस्ति एव, मूर्ध्नि इत्यपि स्यात् विभाषाग्निश्योः इति च रूपं भवद्भिः पठितम् अस्ति एव। अस्तु, भवतु। नाम अत्र तथा विशेषः नास्ति, मूर्धन्यादेशः भवति। मूर्धन्यत्वं नाम किम् इति उक्तं तावदेव। तर्हि कथयति अग्रे, तुराषाड् इति इन्द्रः इति अर्थः भवति इति मया उक्तमेव। कथयति सुलोपे ढत्वे, तुरासाड् ह इत्यस्मात् सुप्रत्ययः, तस्य लोपः भवति ढत्वे, नाम ढत्वं भवति, हकारस्य ढत्वं भवति। तुरासाढ् जष्ट्वेन ढत्वे, तुरासाड् सस्य मूर्धन्यः षकारः तुराषाड् इति रूपं सिद्धं भवति। कथयति सस्य मूर्धन्यः षकारः, नाम षकारः एव कुतः? विवृतप्रयत्नसाम्यात्। अन्येपि मूर्धन्याः वर्तन्ते खलु, अकुह विसर्जनीयादयः, क्षन्तव्यः, ऋटुरषादयः अथवा ऋकारादयः,
ते कुतो न भवन्ति चेत् अन्यैः सह साम्यं नास्ति, सादृश्यं नास्ति, विवृतप्रयत्नसाम्यम् एतेन षकारेण सह वर्तते। अतः अयं षकारः एव अस्य मूर्धन्यादेशत्वात् सकारस्य स्थाने लब्धः भवति इति भावः। एवं खलु विवृतम् ऊष्मणां स्वराणां च शशसहाः ऊष्माणः इति च पठितं खलु। अतः प्रयत्नसाम्यत्वात् षकारः एव अस्य स्थाने उपलब्धो भवति इति भावः। सम्यक् कथयति। वावसानेति चर्त्वपक्षे अपि मूर्धन्यादेशः भवत्येव। एवं खलु। नाम तुराषाड् इति खलु लब्धं। तत्र वावसाने इत्यनेन चर्त्वानन्तरं नाम चर्त्वविधानानन्तरं टकारः अन्ते श्रूयते किल। तुराषाट् अतएव प्रथमाविभक्तेः एकवचने चर्त्वविकल्पात् रूपद्वयं खलु लभ्यते। तुराषाट् तुराषाड् एवं किल। कथयति तत्र वावसानेति चर्त्वपक्षेपि मूर्धन्यः भवत्येव। कुतः कथयति। सूत्रे साडः इति कृतजस्त्वनिर्देशस्य पदान्तोपलक्षणत्वात् इति भावः। एवं खलु। सूत्रे साडः इति यदुक्तं खलु तस्य अयमर्थः न यत् ढकारस्य स्थाने डत्वं विधाय तत्र जश् नाम पदान्तजस्तुद्वारा यद् डत्वं वर्तते अतः डावस्थायामेव षत्वं भविष्यति इति नास्ति। तत्तु नाम कृतजस्तुनिर्देशस्तु पदान्तोपलक्षणत्वात् नाम तत्तु पदान्तत्वं ज्ञापयितुं वर्तते। नाम पदस्य अन्ते यदा एषः डकारः भवति तस्याम् अवस्थायामेव तत्र षत्वं भविष्यति इति उक्तं खलु। साड् रूपस्य सहेः सस्य मूर्धन्यादेशः स्यात्, परन्तु अत्र इतोपि योजनीयं किं पदान्ते। नाम अयं साड् इति पदस्य अन्ते अपेक्षितः इति भावः इति ज्ञापनाय तत्र साड् इति कृतजस्त्वस्य निर्देशः कृतः वर्तते। यतः जष्ट्वाय पदान्तत्वम् अपेक्षितम्। एवं खलु। पदस्य अन्ते यदि अयं साड् नास्ति तदा षत्वं न समीचीनम्। अतः अग्रिमेषु रूपेषु अपि अयं सिद्धान्तः सूक्ष्मतया बुद्धौ स्थापनीयः वर्तते। अत्रैव च सूक्ष्मतया बुद्धौ अवगन्तव्यः वर्तते। नाम साड् इति यदा पदस्य अन्ते भविष्यति नाम पदान्तत्वम् अस्य भविष्यति तदैव अत्र षत्वं नान्यथा। अतः तत्र साड् भवतु साट् वा भवतु विकल्पचर्त्वेन पदान्तत्वम् अपेक्षितम्। अस्य अयं नार्थः यत् साड् इति जष्ट्वयुक्तमेव पदान्ते अपेक्षितं, पक्षे चर्त्वयुक्तं साट् इति पदान्ते भवति तदा षत्वं न भवति। न तथा न, तदापि षत्वं भवति। साड् इति तु पदान्तोपलक्षणत्वं भजते। नाम पदान्तत्वज्ञापनाय साड् इति उक्तं वर्तते। चर्त्वपक्षे अपि षत्वं तु भविष्यत्येव इति भावः। एवं किल। अग्रे कथयति। तुरासाहौ इति इत्युच्यते। नाम एकवचने तु रूपद्वयम् अस्माभिः साधितमेव, द्विवचने इदानीं रूपम् अग्रे उच्यमानं वर्तते। एवं किल। तत्र तुरा साह औ इत्यस्ति खलु। इदानीं कथयति अपदान्तत्वान्न मूर्धन्यः इति उक्तं खलु। इदानीं पदान्तत्वं नास्ति कस्य साड् इत्यस्य। कुतः? यतोहि तत्र भसंज्ञया पदसंज्ञायाः बाधो भवति इति वयं जानीमः। भसंज्ञा च प्रकृते प्राप्ता भवति यस्येति च इत्यनेन इत्यपि वयं जानीमः। अतः प्रकृते पदसंज्ञायाः भसंज्ञायाः बाधात् एवं खलु। तत्र
यः सिद्धान्तः अधुनैव अस्माभिः ज्ञातः किं यत् साड् इति सम्प्राप्तिः झलाञ्जषोन्ते इत्यनेन तदैव भवति यदा पदान्ते अयं हकारः लभ्यते। एवं खलु। अतः पदान्ते एव तत्र इदं षत्वं भविष्यति। साड् इत्यत्र डकारः कदा लप्स्यते? यदा पदान्ते तुरासाः इति शब्दः लप्स्यते, नाम साः इति पदान्ते लप्स्यते। पदान्तत्वञ्च प्रत्ययलक्षणमाश्रित्य अत्र सम्पाद्यते वा न वा? सूयः लुप्तः। किञ्च साड् इति लब्धे सत्येव षत्वं। साड् एव न लब्धः तर्हि षत्वं कुतः? एवं खलु। अतः अजादिविभक्तिः यदा परतः भविष्यति तदा पदान्तत्वं नास्ति, पदसंज्ञायाः भसंज्ञया बाधात्, अतः षत्वमपि न भविष्यति। अतः द्विवचने तुरासाहौ इत्येव रूपं। तुरासाः औ तुरासाहौ इति रूपं कथयति व्याख्याता अग्रे। इत्यादि इति मूले उक्तं खलु। तुरासाहौ तुरासाहः तुराषाढ्भ्याम् इत्यादि नाम अन्यानि रूपाणि अपि अत्र ज्ञातव्यानि। सम्यक्। तत्र बहुवचने नाम प्रथमा बहुवचने तुरासाहः इति रूपं, संबोधन एकवचने हे तुराषाट् हे तुराषाड्, द्विवचने हे तुरासाहौ, बहुवचने हे तुरासाहः। व्याख्याता साक्षात् अग्रे तृतीया विभक्तेः चर्चां कुर्वन्नस्ति। वयं द्वितीयामपि अत्र वदामः। द्वितीया भवति तुरासाहं तुरासाहौ तुरासाहः। क्वापि पदान्तत्वाय अवसरः नास्ति तुरासाः इत्यस्य, अतः डत्वमपि न भवति षत्वमपि न भवति। साड् इति यत्र लप्स्यते तत्रैव षत्वं भविष्यति। तृतीया विभक्तेः एकवचने तुरासाः टा प्रत्यये भ्यामि परतः पदत्वं लभ्यते, अतः डत्वं भवति, अतः साड् इति लभ्यते, अतः षट्त्वमपि भवति। एवम् अग्रेपि अवगन्तव्यम्। अतः द्विवचने तुराषाढ्भ्यां, बहुवचने तुराषाढ्भिः। सम्यक्। चतुर्थी विभक्तेः एकवचने तुरासाहे, द्विवचने तुराषाढ्भ्यां, बहुवचने तुराषाढ्भ्यः। व्याख्यात्रा चतुर्थ्याः एकवचनस्य रूपं प्रदत्तमपि, पञ्चम्याः षष्ठ्याः च एकवचनस्य रूपं दत्तं वर्तते। पञ्चमी विभक्तेः एकवचने तुरासाहः, द्विवचने तुराषाढ्भ्यां, बहुवचने तुराषाढ्भ्यः। षष्ठी विभक्तेः एकवचने तुरासाहः, द्विवचने तुरासाहोः। व्याख्यात्रा रूपं दत्तं वर्तते। तुरासाहोः तुरासाहाम् इति बहुवचने भविष्यति। सप्तमी विभक्तेः एकवचने तुरासाहि, द्विवचने तुरासाहोः, बहुवचने तुराषाट्सु तुराषाट्सु, अर्थात् डस्सि धुट् इति भविष्यति विकल्पेन। अतः रूपद्वयं लिट्सु इतिवत् अस्माकं सविधे उपलब्धं भविष्यति। अतः तुराषाट्सु तुराषाट्सु इति रूपद्वयम् अत्र बोध्यम्। सम्यक्। इति एतावता पदानां साधनाय, नाम तुरासाः इति शब्द सम्बद्धानि यानि पदानि प्रथमतः आरभ्य सप्तम्यन्तानि तानि कथं सिद्ध्यन्ति इति उक्त्वा अग्रे कश्चन विशेषः अस्य तुरासाः शब्दविषये उच्यमानः वर्तते। कथयति व्याख्यातारं पश्यामः। अथ तुरासाः शब्दं व्युत्पादयति इति। तुरासाः शब्दः यः वर्तते तं व्युत्पादयति, तस्य व्युत्पत्तिं कथयति इति भावः। सम्यक्। कथयति तुरं त्वरां सहते इत्यर्थे छन्दसि सः इति। एवं खलु। इति तु मूले न दृश्यते। अस्ति मूले अस्ति। तुरं सहते इत्यर्थे, परन्तु तुरं त्वराम् इति नास्ति। कदाचित् तादृशः अपि पाठः स्यात् क्वचित्। तुरं तस्य अर्थः उक्तः स्यात् त्वराम् इति, परन्तु मम पुरतः तु मूले त्वराम् इति पाठः न दृश्यते। भवतां सविधे कदाचित् तादृशः पाठः यदि स्यात् तर्हि भवन्तः तत्र पश्यन्तु। व्याख्यातुः पुरतः अयं पाठः कदाचित् स्यात्। अस्तु, भवतु नाम। आम्, तर्हि मूले किमुक्तं?
तुरं सहते इत्यर्थे छन्दसि सहः इति णुइः इति उच्यते। मया पूर्वमुक्तमासीत् खलु णुइः वा क्विप् वा। तर्हि णुइः वा क्विप् वा इति निर्णयः अथवा इति विचारः अथवा अयं विमर्शः अधुना अत्र अस्माभिः करिष्यते। समीचीनं। कथयति तुर्न् सहते इत्यर्थे छन्दसि सहः इति णुनिः। व्याख्याता अग्रे कथयति कर्मण्युपपदे अर्थात् तुर् इति कर्म, तुरम् इति कर्म यदा उपपदत्वेन स्वीक्रियते तदा सहेर्णिः नाम सः इति यः धातुः वर्तते तस्मात् णिप्रत्ययः स्यात् छन्दसि इति तदर्थः। कस्य अर्थः अयं छन्दसि सहः इत्यस्य अर्थः। कृदधिकारे इदं सूत्रं भवति। कथयति णकारः इति उपधः वृद्धिः भवति अर्थात् सः इत्यत्र यः सकारोत्तरवर्ती अवर्णः वर्तते उपधः भूतः सः वृद्धिं प्राप्नोति। अपृक्तलोपः नाम सु इत्यस्य स इति यः अवशिष्टः भवति नैव णि इति प्रत्ययः व इति अवशिष्टः भवति। यथा णकारस्य इति संज्ञा भवति, इकारः उच्चारणार्थकः भवति, अवशिष्टः एकः वकारः, तस्यापि लोपः भवति। कथयति ननु णिप्रत्ययस्य छन्दो विषयत्वेन छन्दसि सहः इत्युक्तं खलु। छन्दसि सहः सहः इत्यत्र तदेव सहमर्षण इत्येव धातुः विवक्षितः वर्तते। कथयति छन्दो विषयत्वेन नाम छन्दसि खलु एषा व्यवस्था तु। कथयति तुरासाः शब्दस्य, तुरासाः इति यः शब्दः वर्तते तस्य कथं लोके प्रयोगः, लोके कथं प्रयोगः युज्यते। भवता तु तत्र वैदिकप्रकरणं पृथक् कृतं वर्तते। यदि भवान् लौकिकानां वैदिकानां सर्वेषां व्यवस्थां युगपत् कथयन्नस्ति तर्हि तु अङ्गीकुर्मः, अस्तु भवान् मध्ये एतस्य शब्दस्य विषये किञ्चिदत्र उक्तवान्, परन्तु तथा तु नास्ति। भवान् तु वैदिकीं प्रक्रियां ग्रन्थान्ते स्थापितवान् वर्तते। अतः अत्र लौकिके प्रकरणे लौकिकशब्दव्याख्यानावसरे कथं णिप्रत्ययान्तः शब्दः तुरासाः इति भवता व्याख्यायमानः वर्तते इति प्रश्नः। कथयति इत्यतः आह नाम अतः कथयति, समाधानं कथयति लोके द्विती मूले पश्यन्तु लोके तु साहयते क्विप् इति कथयति सहेहण्यन्तात् क्विपि नाम सः यः धातुः वर्तते तस्मात् ण्यन्तात् क्विपि णिलोपे नाम साहयतेः इत्यत्र कथनस्य प्रयोजनं किम् अस्ति नाम साहयति इति ष्टिपानिर्देशः कृतः वर्तते परन्तु ण्यन्तात् निर्देशः कृतः वर्तते इत्यपि स्मर्तव्यम्। एवं किल लोके तु साहयतेः क्विपि नाम ण्यन्तात् क्विप् भवति, णिलोपे णेः लोपः भवति, अपृक्तलोपे च नाम सोर्लोपः भवति, किमवशिष्यते साह इत्येव खलु अवशिष्यते। अपृक्तलोपे च सति लोके प्रयोज्य लोके प्रयोज्यः इति भावः नाम अयं प्रयोगः लोके प्रयोक्तुं शक्यः ण्यन्तात् क्विपि सति, तदा अस्य प्रयोगः लोकेपि सिद्धो भवति इति। यथा ण्यन्तः साहि इति धातुः लप्स्यते अयं, तस्मात् क्विप् कृतः क्विपि सति णेः अपि लोपः भवति, प्रत्ययलक्षणमाश्रित्य तदेव उपधः वृद्ध्यादिकं तथैव तिष्ठति, साह् इति अस्माकं सविधे लब्धं भवति। समीचीनम्। अतः एवं रीत्या अयं शब्दः साधयितुं शक्यते, परन्तु तत्र वर्तते काचित् विप्रतिपत्तिः इतोपि। अतः तत्र कथयति किं कथयति ननु अग्रे कथयति न हि वृत्तिवृषिव्यधि रुचिसहितनिषु क्वौ इति हि सहौ नाम एतत् सूत्रं वर्तते। सहौ क्विबन्ते परे एव पूर्वपदस्य विहितः दीर्घः
एवं खलु कुवन्ते परे एव पूर्वपदस्य विहितः दीर्घः कथम् इह स्यात् एवं खलु नाम तत्र अधुना विषयः कः प्रचलति चेत् तूर इति खलु उपपदं तुरा इति तु नास्ति खलु वा न वा तर्हि तुर इत्यत्र रेफोत्तरवर्ती यः अकारः वर्तते सः एवम् अकारः वर्तते सः आकाररूपेण कथं वा श्रूयते कथं तस्य दीर्घविधानम् इति तु न उक्तं भवद्भिः दीर्घविधानार्थम् एकं सूत्रं वर्तते षाष्ठं सूत्रम् अर्थात् षष्ठाध्याये पठितं किं न हि वृत्तिवृषिव्यधिरुचिसहितनिषुक्वौ किमुच्यते तेन इति चेत् नाम न हि वृत्तिवृषिव्यधिरुचितसहितनि पश्यन्तु सहि इत्यपि वर्तते तत्र इत्येतेषु क्विपप्रत्ययान्तेषु उत्तरपदेषु नाम एते क्विपप्रत्ययान्ताः यदा परतः भवन्ति तदा पूर्वपदस्य दीर्घः भवति इति उच्यते संहितायां विषये नाम यदा पूर्वपदं तत्र संहितां भजते समासादिकारणात् समीचीनं तर्हि तत्र उच्यते इति हि सहौ क्विबन्ते परे एव पूर्वपदस्य विहितः दीर्घः कथमिह स्यात् नाम क्विबन्ते परतः एव दीर्घः भवति अत्र तु आदौ अस्माभिः णिच् विहितः नाम ण्यन्तः परतः वर्तते तदनन्तरं क्विब वर्तते अतः प्रकृते दीर्घः कथं स्यात् इति चेत् उच्यते अन्येषामपि इति मूले पश्यन्तु अन्येषामपि इति पूर्वपदस्य दीर्घः नाम तत्रैव एकं सूत्रमितोपि पठ्यते अन्येषामपि दृश्यते नाम अयं दीर्घः न हि वृत्त्यादयः ये धातवः वर्तन्ते शुद्धक्विबन्ताः तदतिरिच्य अन्ये केचन धातवः सन्ति येभ्यः दृश्यते अयं दीर्घः अतः तत् अन्यकोटौ नाम अन्येषाम् इत्यत्र अन्यकोटौ अयं ण्यन्तः धातुः ण्यन्तकुबन्तः धातुः अपि ग्राह्यः इति भावः अतः अस्मिन् ण्यन्तकुबन्तधातौ परतः अपि तुर इत्यत्र रेफोत्तरवर्ती यः अकारः वर्तते तस्य अकारस्य दीर्घः वक्तव्यः इति भावः समीचीनम् अतः तुर इत्यत्र रेफोत्तरवर्ती यः अकारः तस्य अकारस्य दीर्घविधानस्य उपायमपि ग्रन्थकारः अत्र सूचयन् अस्ति यद्यपि तत् सूत्रं सर्वम् अस्माभिः अग्रे पठनीयं वर्तते तथापि समीचीनं ततः अग्रे व्याख्याता कथयति मूले तु विषयः सम्पन्नः अग्रे कथयति सहेः किं नाम सहेः साडस्सः इत्यत्र सहेः इति कुतः उच्यते तद्विषये कथयन् अस्ति सहेः किं डकारेण सहितः सडः मृडादिशब्दः सः यस्य नाम सोऽपि लक्षणया सडः एवं खलु डकारेण सहितः सडः इति कश्चन शब्दः वर्तते कः सडः कथयति कः मृडादिशब्दः मृड इति शब्दः यः वर्तते सः सडः वर्तते कुतः यतोहि सः मृड इति शब्दः डकारेण सहितः वर्तते अतः मृड इति शब्दं वक्तुं वयम् एकं शब्दं वदामः सडः अयं मृड शब्दः कीदृशः सडः वर्तते एवं खलु सः यस्य नाम सोऽपि लक्षणया सडः एवं खलु नाम सडः इति यस्य नाम वर्तते सोऽपि सडः एव वर्तते अर्थात् मृड शब्दः अपि सडः एव वर्तते कुतः तस्य विशेषणम् इदं वर्तते अथवा तस्य नाम इदं वर्तते कल्प्यते एका कल्पना एवं खलु परन्तु कल्पना युज्यते यतः दुष्टा कल्पना नास्ति शास्त्रीया एव कल्पना अस्ति कथयति तस्यापत्यं साडिः सडस्य अपत्यं साडिः नाम लक्षणया किमुक्तं मृडादिशब्दः सडः वर्तते कश्चन वर्तते तस्य नाम मृडः तस्य डकारेण सहितः सः शब्दः वर्तते अतः सः शब्दः सडः वर्तते लक्षणया सः
अपि सडः एव वर्तते। नाम मृडः यः वर्तते सः सडः वर्तते। कुतः? यतः डकारेण सहितः तस्य नामाक्षरं वर्तते। अतः लक्षणां पुरस्कृत्य वयं मृडम् अपि सडम् इति वदन्तः स्मः। लक्षणया इदं साध्यते। सम्यक् कथयति तस्यापत्यं साडिः अत इयं नाम सड् इति यथा दक्षस्य अपत्यं दाक्षिः, दशरथस्य अपत्यं दाशरथिः, तद्वत् प्रकृते सडस्य अपत्यं साडिः। एवं खलु कथयति अत इं नाम अपत्यार्थकः सडशब्दात् इयं प्रत्ययः भवति। सड इय सड इ आदिवृद्धिः साड इ डकारोत्तरवर्ती यः अकारः वर्तते तस्य यस्य चित्तेन लोपः साड् इ साडि विभक्तिकार्ये कृते साडिः इति रूपं सिद्धं भवति। एवं खलु अग्रे कथयति यस्येति च इत्यकारलोपः नाम साड इति सत्यं साड इ इत्यवस्थायां डकारोत्तरवर्तिनः अकारस्य लोपः भवति। साडि आदिवृद्धिः अर्थात् अधुनैव मया यदुक्तं तद्धितेषु चामादेः इति तद्धितेषु पठिष्यते आदिवृद्धिः भवति। साडिरिति रूपं नाम साडिः इति रूपं सिद्धं भवति। कथयति अत्र मूर्धन्यः अत्र न मूर्धन्यः कुतः? यतः सहेः सकाशात् लब्धः साड् इति नास्ति एषः अथवा साडी इति नास्ति एषः। एवं खलु अत्र मूर्धन्यः न भवति इति भाष्ये स्थितम् इति भाष्ये तत्र चर्चायाः अवसरे चर्चितं वर्तते इति भाष्ये अयं विचारः तिष्ठति इति भावः। सम्यक् अग्रे कथयति व्याख्याता इति हान्ताः इति नाम हकारान्ताः शब्दाः हलन्तपुल्लिङ्गप्रकरणेषु सम्पन्नाः भवन्ति इति भावः। सम्यक् तर्हि मित्राणि पश्यन्तु तत्र लिह इत्यतः आरभ्य अस्माभिः लिह शब्दः पठितः, तदनन्तरं दुह शब्दः पठितः, द्रुहादयः शब्दाः पठिताः एवं किल। तदनन्तरं विश्ववाह इति शब्दः पठितः, ततः अनडुः शब्दः पठितः एवं किल। तदनन्तरं तुरासाः शब्दः एषः पठितः। तर्हि केषुचित् प्रसिद्धेषु शब्देषु तत्र प्रक्रियानुरोधेन अस्माभिः रूपवैलक्षण्यं दृष्टम्। यद्यपि रूपवैलक्षण्यं प्रक्रियानुरोधेन न भवति, रूपवैलक्षण्यं तु वाङ्मये पूर्वमेव वर्तते। शब्दाः तु पूर्वमेव वर्तन्ते, सूत्रैः अस्माभिः व्युत्पादनं कृतं। किञ्च हकारान्तपुल्लिङ्गशब्दानां समग्रापि व्यवस्था अस्माभिः ज्ञाता। अधुना पुल्लिङ्गः यदि कश्चन शब्दः हकारान्तः तर्हि तद्विषये वयं निर्णयं कर्तुं शक्नुमः यत् अस्य रूपाणि कथं भविष्यन्ति, कथम् अस्य वयं प्रयोगं कर्तुं शक्नुमः इति। समीचीनं। मूलेऽपि उक्तम् इति हान्ताः हकारान्तः सम्पन्नाः। इदानीं कः क्रमः वर्तते, कस्य व्यञ्जनस्य क्रमः वर्तते अग्रे हल् प्रत्याहारे इति चेत् यकारान्तस्य भवति। हयवरट् इति खलु वदामः वयं। यकारान्तः अग्रिमः भवति, परन्तु यकारान्तः शब्दः तावत् दुर्लभः अथवा न लभ्यते इति कृत्वा तेषाम् अत्र निर्वचनं न क्रियमाणं वर्तते। कदाचित् दुर्लभतया अयशब्दः यकारान्तः अथवा आय इति शब्दः, आदेशः अस्ति खलु एचोयवायावः इत्यत्र अय अथवा आय, सः शब्दः स्यादपि, परन्तु तत्र विशेषः यः कोऽपि नास्ति। हलन्ताः शब्दाः यथा अन्यत्र सर्वत्र भवन्ति तद्वदेव अत्रापि तेषां रूपाणि भविष्यन्ति। अयौ आयः, अयौ अयः, अयम् अयौ अयः, अये ऐभ्याम् ऐभिः इति एवं रीत्या तत्रापि रूपाणि भवन्ति। तत्र विशेषः नास्ति इति कृत्वा तद्विषये अत्र न किमपि उक्तं ग्रन्थकारेण। यत्र विशेषः वर्तते
तत्र एव सः अग्रे कथयन् अस्ति। अतः यकारान्तेषु विशेषः नास्ति इति कृत्वा ह य व वकारान्तान् शब्दान् आदाय अधुना अग्रे कथयन् अस्ति। यतः तत्र केचन विशेषाः सन्ति, ते विशेषाः अस्माभिः वर्तन्ते, श्रोतव्याः, ज्ञेयाश्च। कथयति व्याख्याता अथ वकारान्ता निरूप्यन्ते। नाम अधुना ग्रन्थकारः वकारान्तानां शब्दानां निरूपणम् आरभते। तत्रापि वकारान्ताः इमे पुल्लिङ्गे एव इत्यपि तत्र स्मर्तव्यम्। एवं किल। तर्हि तत्र उच्यते अग्रे दिवशब्दः स्त्रीलिङ्गः इति व्याख्याता प्रवेशयन् अस्ति। मूले यत् सूत्रमग्रे पठिष्यते तत् सूत्रस्य अवतरणिकां कथयन् अस्ति। दिवशब्दः स्त्रीलिङ्गः। तत्र प्रमाणं ददाति। द्यौ दिवौ द्वे स्त्रियाम् अभ्रं व्योम पुष्करम् अम्बरम् इत्यमरः। तर्हि भवन्तः चिन्तयेयुः, स्त्रीलिङ्गश्चेत् अत्र किमर्थं स्मारयन् अस्ति अथवा वदन् अस्ति एषः ग्रन्थकारः। हलन्तस्त्रीलिङ्गप्रकरणे वक्तव्यं खलु, अयं तु हलन्तपुल्लिङ्ग, इदं तु हलन्तपुल्लिङ्गप्रकरणं वर्तते इति चेत् न, तस्य सम्बन्धः वर्तते। अग्रे कथयति सु शोभना, सु अर्थात् शोभना, द्यौः दिव् इति शब्दस्य प्रथमविभक्तेः एकवचने स्त्रीलिङ्गे किं रूपं भवति? द्यौः। कथयति सु शोभना द्यौः यस्य इति बहुव्रीहौ, नाम बहुव्रीहिः अत्र स्वीक्रियते। पुंसि सुदिव स इति स्थिते, अर्थात् तत्र सुशोभना द्यौः इति लौकिकविग्रहः भवति, अलौकिकविग्रहः सुदिव इत्येवं रीत्या भवति। तत्र नाम नैव, अलौकिकविग्रहः सुदिव सु इति भवति। अनेकमन्यपदार्थ इत्यनेन बहुव्रीहिः इति समासः भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति, सुदिव इति लभ्यते। एवं खलु। कथयति इति स्थिते दिव औत् सूत्रमारभ्यते। दिव औत् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। वकारान्तेषु च अस्माकं सविधे सुदिव इति शब्दः वर्तते, तस्मात् सुप्रत्ययः परतः भवति, अस्ति इति च अस्माभिः बुद्धौ स्थापनीयं। सम्यक्। कथयति सुदिव स इति स्थिते, नैव कथयति दिव औत् इति पठितं खलु। अस्य पदच्छेदं पश्यामः। अदु दिवः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। औत्, औत् इति प्रथमान्तं भवति, अर्थात् प्रथमाविभक्तेः एकवचनान्तं भवति। एवं खलु। तत्र तकारः वर्तते, परन्तु तस्य ग्रहणं न भवति। औ इत्येव अस्माभिः अत्र ग्राह्यम् इति स्मर्तव्यम्। समीचीनम्। अग्रे कथयति सावनडुहः इत्यतः सौ इत्यनुवर्तते। अस्मात् सूत्रात् सौ इत्यस्य अनुवर्तनं भवति। एवम् इति एव एतच्च सूत्रम् अस्माभिः पठितमेव वर्तते अत्रैव प्रकरणे। कथयति दिवः इति षष्ठ्यन्तं दिवेर्डिविः इत्यमुणादिकं। नाम दिवधातोः डिव् इति प्रत्ययः क्रियते। मूलधातुः अत्र दिव्, दिवुक्रीडा विजिगीषा इत्यादिषु अर्थेषु भवति खलु। तस्मात् डिवि प्रत्ययः क्रियते। डिवि इत्यस्य इव् अवशिष्यते। कः अवशिष्यते? इव्। डकारः उच्चारणार्थः, वि इत्यत्र नाम अन्त्यः इकारः अपि उच्चारणार्थः, इव् इव इति अवशिष्यते। सम्यक्। डित्वात् दिव् इति धातोः
इव इत्यस्य लोपः भवति, टेः लोपः भवति। अतः किमवशिष्यते? द इव, दिव, अर्थात् अनन्तरमपि दिव् इत्येव लभ्यते, परन्तु अस्य पदत्वं खलु सम्पादनीयं, तदर्थं कश्चन तत्र उणादिसूत्रेण उक्तः उपायः एषः। सम्यक्। दिव् इति शब्दः भवति, अतः धातुरपि भवति। धातोः शब्दत्वप्रतिपादनम् औणादिकसूत्रेण भवति। उणादि सूत्रैः विहिताः प्रत्ययाः अपि कृतकोटौ एव अन्तर्भवन्ति, अर्थात् कृतसंज्ञकाः भवन्ति। तेषां विधानेन अपि कृदन्ताः शब्दाः एव सिद्ध्यन्ति इति भावः। सम्यक्। अग्रे कथयति, इत्यौणादिकम् अव्युत्पन्नं वा प्रातिपदिकं गृह्यते इति। अथवा उणादीनां विषये पक्षद्वयं वर्तते खलु, उणादयः व्युत्पन्नानि प्रातिपदिकानि, उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति। अतः साक्षात् दिव् इति अव्युत्पन्नं प्रातिपदिकं वा ग्राह्यं। कथयति, न तु दिवुक्रीडादौ इति धातुः। ओह्, सः धातुः नास्ति अत्र, एवं वा? दिवुक्रीडादौ, दिवुक्रीडा, विजिगीषा इत्यादि धातुः अत्र नास्ति। तर्हि कथयति कुतः? निरनुबन्धकग्रहणेन सानुबन्धकस्य इति न्यायात्। निरनुबन्धकग्रहणे सानुबन्धकस्य ग्रहणं न भवति इति। एवं खलु? नाम दिवु इति उकारान्तानुबन्धसहितस्य निर्देशः सूत्रे नास्ति खलु, अतः तस्य निर्देशः अत्र नास्ति इति प्रायः कथयितुम् इच्छति व्याख्याता। परन्तु दिवेर्डिविः इति यत् व्याख्याता कथयन्नस्ति, तर्हि तत्र दिवुविजिगीषा इत्यादिः धातुः न गृहीतः इति कथयति, परन्तु तत्र व्युत्पत्तिपक्षे अपि एवं खलु, व्युत्पत्तिपक्षे अपि कः धातुः ग्राह्यः? सत्यं, सत्यं, दिवि इत्येव ग्राह्यः, सत्यं। दिवि प्रीणने इति धातुः वर्तते, स एव अत्र ग्राह्यः। दिवु इति यः विजिगीषादिषु वर्तते धातुः, सः न ग्राह्यः। दिवि प्रीणने इत्येव धातुः ग्राह्यः, परन्तु अनुबन्धस्तु तत्रापि वर्तते। तर्हि निरनुबन्धकग्रहणे सानुबन्धकस्य ग्रहणम् इति यदुच्यते, तत्तु दिवि प्रीणने इत्यत्रापि प्रवर्तेत एव किल। किञ्च दिवधातुः कश्चन अपि तत्र अनुबन्धरहितः तु न दृश्यते। अतः व्याख्यातुः विवक्षा का इति अत्र किञ्चित् चिन्तनीयं वर्तते, एवं किल। अथवा अव्युत्पन्नप्रातिपदिकत्वपक्षे, परन्तु अव्युत्पन्नप्रातिपदिकत्वं यदि गृहीतं तर्हि तु तत्र धातुः नास्ति, प्रत्ययो नास्ति, यत्किमपि नास्ति, साक्षात् शब्दः वर्तते। यत्तु व्याख्यात्रा उक्तं, न तु दिवुक्रीडादौ इति धातुः निरनुबन्धकग्रहणेन न सानुबन्धकस्य इति न्यायात्, तर्हि सः विषयः तु दिवेर्डिभिः इति यदुच्यमानं वर्तते तद्विषये स्यात्, वा न वा? तर्हि दिवेर्डिवि इत्यत्र तर्हि दिवि इति धातुः न स्यात्। तत्र यः इकारः श्रूयमाणः वर्तते दिवेः इति, नाम दिवि इत्यस्य पञ्चम्यन्तं यत् श्रूयमाणं वर्तते, तद् सः इकारनिर्देशः वा मन्तव्यः। तर्हि चेत् निरनुबन्धकत्वम् अस्य कर्तुं शक्यते। तथा चेत् दिवुक्रीडादौ यः धातुः वर्तते सः अत्र न ग्राह्यः, तद्भिन्नः धातुः एव अत्र ग्राह्यः इति व्याख्यात्रा विवक्षितं स्यात् इति अहं चिन्तयामि। विशेषं भवन्तः अपि पश्यन्तु। इतोपि अधिक विशेषाय उद्ग्रन्थेषु अस्माभिः तत्र दर्शनं कर्तव्यं भवेत् अत्रत्यस्य स्थलस्य। सद्यः एतावत् विचिन्त्य अग्रे गच्छामः, यतः सद्यः अस्माकं लक्ष्यं तु भिन्नम् अस्ति। अस्तु, कथयति, तदाह दिविति प्रातिपदिकस्येति। मूले पश्यन्तु, दिव इति प्रातिपदिकस्य नाम तदेव अव्युत्पन्नं प्रातिपदिकत्वं वा अथवा औणादिकः डिवि प्रत्ययान्तः दिव इति यः शब्दः सिद्धः भवति अथवा यत् प्रातिपदिकं सिद्धं भवति तस्य औत् स्यात् सौ परे। नाम प्रातिपदिकस्य स्थाने औत् इति भवति, सौ प्रत्ययः यदा परतः भवति तदा कथयति अग्रे। नाम अत्र दिव इत्यत्र यः अन्ते वर्तते वकारः खलु, तस्य वकारस्य स्थाने अयम् औ इति आदेशः भवति इति अस्माभिः अग्रे पठिष्यते।
परन्तु तत्र व्याख्याता किञ्चित् कथयन् अस्ति, पश्यामः। औत् इति तकारः उच्चारणार्थः, एवं खलु। अयं तकारः केवलः उच्चारणाय एव स्वीकृतः वर्तते, अन्यत् प्रयोजनं नास्ति अत्र। कथयति न त्वादेशे तकारः श्रूयते, नाम आदेशे अपि तकारः भवतु इति एतदर्थं नास्ति अयं तकारः, एवं खलु। तपरकरणत्वमपि अत्र, नाम तपरस्तत्कालस्य इति प्रयोजनमपि अत्र न वक्तुं शक्यते। कुतः? यतः विधीयमानः अण् अस्ति एषः। विधीयमानः अण् तु सवर्णिनः न गृह्णाति खलु। कथयति नत्वादेशे तकारः श्रूयते। एवञ्च कथयति एवञ्च अनेकाल्त्वप्रयुक्तं सर्वादेशत्वं न, अर्थात् तकारः अपि आदेशस्य एव अङ्गभूतः, अतः अनेकाल्शित् सर्वस्य इत्यनेन सूत्रेण अयम् आदेशः अनेकाल् वर्तते इति तु न वक्तव्यम् इत्युच्यते। कथयति तकारस्य इतसंज्ञा तु न, नाम अयम् इतसंज्ञकः वर्तते इत्यपि नास्ति। कुतः? फलाभावात्। फलं नाम प्रयोजनं, किमपि प्रयोजनं नास्ति, एवं खलु। अतः उच्चारणार्थः, उच्चारणसौकर्यार्थः अयं स्वीकृतः वर्तते इत्येव कथयति। तित्स्वरितस्य तु नात्र सम्भवः, नाम फलं कुतः न भोः? तित्स्वरितं तितः आश्रित्य स्वरे विशेषः भवति, विशिष्टः स्वरः तत्र प्रवर्तते, तित्स्वरितम् इत्येव तत्र उच्यते। नाम तस्य अत्र सम्भवः नास्ति। कुतः? कथयति तिथिप्रत्ययग्रहणम् इति वार्तिकात्। नाम तिथि तत्र प्रत्ययस्य एव ग्रहणं कर्तव्यं, नाम प्रत्ययः एव तित् अपेक्षितः। तस्य स्थाने कश्चन विहितः आदेशः अथवा तस्य कश्चन विहितः अन्यप्रकारेण कश्चन आगमो वा तित् अस्ति, सः न ग्राह्यः इति भावः। तद् सर्वमपि स्वरप्रकरणे स्फुटीभविष्यति। अग्रे कथयति ननु सुदिवस् इति स्थिते वकारस्य औत्वे, एवं खलु, सुदि औ स इति खलु स्थितिः। कथयति इकारस्य यणि, अर्थात् दि औ अनयोः स्थाने, यतः वकारस्य स्थाने औ इति आगतः, अतः दि औ अनयोः स्थाने यण् भवति खलु, सुद्यौ इति भवति खलु। कथयति यणि औकारस्य स्थानिवत्वेन, वकारस्य औ इति विहितः खलु, अतः औ इदानीं स्थानिवद्भावं प्राप्नुयात्, आदेशः स्थानिवत् स्यात्, एवं खलु। कथयति स्थानिवत्वेन हल्त्वात्, नाम इदानीम् एषः औ हल्त्वं भजते स्थानिवद्भावेन, एवं खलु। कथयति हल्न्यादिना सोर्लोपः, नाम इदानीं हलन्तत्वं, नाम औ इति आदेशानन्तरम् अपि हलन्तत्वमेव अस्य शब्दस्य स्यात् इति कृत्वा सुलोपः स्यात्, वा न वा? कथयति सुलोपः स्यात्। सुलोपः यदि स्यात् तर्हि सुद्यौः इति रूपं न लभ्येत। सुद्यौ इत्येव अनिष्टं रूपं स्यात् हलन्तपुल्लिङ्गे अपि अत्र इत्यतः किमाह अल्विधित्वेनेति मूले पश्यन्तु। अल्विधित्वेन स्थानिवत्वाभावात् हल्ङ्याभ्यः इति सुलोपो न, नाम अत्र अल्विधिः अस्ति भोः, अल्विधौ स्थानिवद्भावः कथमुच्यते? न अल्विधौ इत्युक्तं खलु। तदेव अग्रे कथयति औकारादेशस्थानीभूतात् वकारात्मकहलः परत्वम् आश्रित्य प्रवर्तमानस्य सुलोपस्य अल्विधित्वात् इति भावः। नाम सुलोपः यः वर्तते सः अलम् अलाश्रयं तत्र करिष्यति, अतः अलविधिः अत्र वर्तते। अतः अलविधौ तु स्थानिवद्भावः नास्ति, सूत्रे एव उक्तं वर्तते स्थानिवदादेशः अनल्विधौ, अल्विधौ न अनल्विधावेव इति तत्र अस्माभिः विस्तरेण पठितमेव वर्तते, एवं खलु। सुद्यौः इति सिद्ध्यति। समीचीनम्। इदानीमत्र जिज्ञासा जायेत अस्माकम् अध्येतॄणां, भोः दिव औत् इति तु दिव् इत्यस्य वकारस्य एव औदादेशः उक्तः, वा न वा?
अयं तु दिवशब्दः नास्ति खलु, अयं तु सुदिवशब्दः वर्तते खलु, दिवन्तः एषः शब्दः वर्तते खलु। अतः दिवन्तस्यापि औदादेशः कथम् इति चेत् तत्र व्याख्याता कथयति, पश्यन्तु। आङ्गत्वात् तदन्तस्यापि औत्वे, नाम अङ्गाधिकारे इदं सूत्रं पठितं वर्तते। किं दिव औ, पश्यन्तु सप्तमाध्यायस्य प्रथमे पादे अङ्गाधिकारे अन्तर्भवति। अङ्गाधिकारश्च अङ्गस्य इत्यत्र ज्ञातः अस्माभिः पूर्वं यदा तत् सूत्रं पठितं। षष्ठाध्यायस्य पादस्य प्रथमसूत्रादारभ्य सप्तमान्तः अङ्गाधिकारः भवति। अतः अङ्गाधिकारे इदम् आगच्छति। अतः पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषायाः उपस्थित्या प्रकृते एवं खलु, तदन्तस्य अर्थात् सुदिव इति दिवन्तस्यापि प्रकृते औत्वं भवति इति। आङ्गत्वात् तदन्तस्याप्यौत्वे यण् ऋत्वविसर्गौ, नाम सु इत्यस्य ऋत्वं भवति ससजुषोरुः, ततः खरवसानयोः विसर्जनीयः इत्यनेन तस्य विसर्गः भवति सुद्य ऊहौ इति रूपं तत्र अस्माभिः साध्यते। समीचीनम्। इति प्रथमाविभक्तेः एकवचने वकारान्तस्य शब्दस्य अस्य रूपम् अस्माभिः दृष्टम्। अग्रे कथयति सुदिवौ, परन्तु सर्वस्यापि वकारान्तस्य एवं रूपाणि स्युः इत्यपि नास्ति। यतः दिवः एव औत् उक्तः वर्तते। यत्र दिव एव नास्ति वकारान्ते शब्दे तत्र कथम् औत् एवं खलु। अतः तत्र औत् न भविष्यति, तावदेव। तत्र सोर्लोपः भविष्यति हल्ङ्यादिना, तावदेव। परन्तु तादृशः शब्दः कः इति तु मृग्यं द्रष्टव्यम्। अस्तु, यदि स्यात् तर्हि कथयति स्म व्याख्या ग्रन्थकारः, परन्तु अस्तु, कदाचित् लभ्येत यदि वाङ्मये तर्हि जागरूकैः भाव्यं। झटिति औदादेशाय न प्रवर्तितव्यम्। अस्तु, द्विवचने अर्थात् प्रथमाविभक्तेः द्विवचने तत्र रूपं प्रदत्तं सुदिवौ इति। मूले एव अस्ति सुदिव औ। कथयति अजादिषु सुदिवशब्दः अविकृत एव इति भावः। नाम अजादिविभक्तिः यदा यदा परतः लप्स्यते तदा तु एषः अविकृत एव, तत्र नास्ति क्लेशः। नाम तत्र यत्किमपि परिवर्तनं न भवति, सः वकारः तथैव तिष्ठति। अतः सुदिव औ इत्यवस्थायां वकारस्य औत्वं तु न भवति, अतः औत्वं तु सुप्रत्यये परतः एव भवति। अतः सुदिव औ इति सम्मेलनेन सुदिवौ इति रूपं तत्र सिद्धं भवति। कथयति भ्यामादौ हलिविशेषमाः। नाम भ्यामादयः हलादिविभक्तयः याः वर्तन्ते तत्र तु कश्चन विशेषः वर्तते। सः विशेषः अस्माभिः पठनीयः वर्तते। अतः सूत्रम् अग्रे उच्यते। सुदिवभ्याम् इत्यवस्थायां सूत्रम् आरभ्यते। दिव उत् इति सूत्रे प्रथमं पदं वर्तते दिवः, षष्ठ्यन्तं पदं भवति तत्। यथा गतसूत्रे दिवः इति षष्ठ्यन्तं पठितम्। सप्तमाध्यायस्य प्रथमपादस्य एव इदं सूत्रं, परन्तु इदं पञ्चपञ्चाशं सूत्रं भवति। दिव औत् इति तु 84तमं सूत्रं भवति। कथयति पदपरिचयं वयं प्राप्नुवन्तः स्मः। दिवः इति षष्ठ्यन्तम्, उत् इति पञ्चम्यन्तं, क्षन्तव्यम्, उत् इति प्रथमान्तं। ततः किं किं प्रकृते अनुवर्तते इति द्रष्टव्यं। प्रकृते एङः पदान्तादति इत्यस्मात् एङः नैव पदान्ते इति अनुवर्तते। तस्य अनुवर्तनम् अत्र अस्ति। अतः पदान्तार्थः अत्र लब्धः भवति। अन्तादेश इति मूले पश्यन्तु, सूत्रार्थः कृतः खलु। दिवः अन्तादेशः उकारः स्यात् पदान्ते। कथयति अलोन्त्यसूत्रलभ्यमिदम् इति। एवं किल। अग्रे च कथयति अस्तु, अत्र सूत्रार्थविषये अस्ति कश्चन इतोपि विशेषः। वयं तं विशेषम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।